वायुपित्तं कफश्चेति त्रयो दोषाः समासतः विकृता अविकृता देहं घ्नन्ति ते वर्धयन्ति च ते व्यापिनो अपि रुन्नाभ्यो अधो मध्योर्ध्व संश्रयः वयोः रात्रिभुक्तानां तेन्तमध्यादिगाः क्रमात् तैर्भवेद्विषमस्तीक्ष्णो मन्दश्चाग्निसमः समः कोष्ठक्रूरो मृदुर्मध्यो मध्यस्यातैः समैरपि शुक्रार्तवस्थैर्जन्मादौ विषेणेव विषक्रिमेः तैश्च तींस्रप्रकृतयो हीनमध्योत्तमः पृथक् समधातु समस्तासु श्रेष्ठा निन्द्याद्विदोषजाः तत्र रुक्षो लघुशीतः खरः सूक्ष्मच्चलो नीलः पित्तं सस्नेहतीक्ष्णोष्णं लघुविस्रंसरं द्रवम् स्निग्धशीतो गुरुर्मन्द श्लक्ष्णो मृत्स्नस्थिरः कफः संसर्गसन्निपातश्च तद्वित्रीक्षयकोपतः रसासृक्मांसमेदोऽस्थि मज्जा शुक्राणि धातवः सप्तदुष्यः मलाशकृत् सप्तदुष्यामलामूत्र शकृत्स्वेदोदयोऽपि च वृद्धिसमानैः सर्वेषां विपरीतैः विपर्ययः रसास्वादं ललवण तिक्तोष्णकषायकः षड्द्रव्यमाश्रितास्ते च यथा पूर्वं बलावहा तत्राद्यामारुतं घ्नन्ति त्रयास्तिक्तादया कफम् कषायतिक्तमधुराः पित्तम् अन्ये तु कुर्वते शमनं कोपनं स्वस्थहितं द्रव्यमिति त्रिधा उष्णशीतगुणोत्कर्षात् तत्र वीर्यं द्विधा स्मृतम् त्रिधा विपाको द्रव्यस्य स्वादं लक्कटुकात्मकः गुरुमन्दहिमस्निग्ध श्लक्ष्णः सान्द्रः मृदुस्थिरः गुणः ससूक्ष्मविशदा विंशन्ति स विपर्ययः कालार्थकर्मणां योगो हीनमिथ्यातिमात्रकः सम्यक् योगश्च विज्ञेयो रोगारोगैककारणम् रोगस्तु दोषवैषम्यम् दोषसाम्यम् अरोगता
निजागन्तु विभागेन तत्र रोगाद्विधा स्मृताः तेषां कायमनोभेदात् अधिष्ठानम् अपि द्विधा रजस्तमश्च मनसौ द्वौ च दोषवुदाहृतौ दर्शनं स्पर्शनं प्रश्नैः परीक्षेत च रोगिणां रोगं निदान प्राग्रूप लक्षणोपशयाप्तिभिः भूमिदेह प्रभेदेन देशम् आहूरिह द्विधा जाङ्गलं वात भूयिष्ठम् अनुपं तु कफोल्बणम् साधारणं सममलं त्रिधा भूदेशमादिशेत् क्षणादिव्याधवस्था च कालो भेषज योगकृत् शोधनं शमनं चेति समसादौषधं द्विधा शरीरजानां दोषाणां क्रमेण परमौषधम् बस्तिविरेको वमनं तथा तैलं घृतं मधु धीधैर्य आत्मादिविज्ञानं मनोदोषौषधं परम् विषक्द्रव्याणुपस्थाता रोगिपादचतुष्टयम् चिकित्सितस्य निर्दिष्टं प्रत्येकं तच्चतुर्गुणम् दक्षस्तीर्थार्थशास्त्रार्थो दृष्टकर्माशुचिर्भिषक् बहुकल्पं बहुगुणं सम्पन्नं योग्यमौषधम् अनुरक्तः शुचिर्दक्षो बुद्धिमान् परिचारकः आढ्यो रोगी भिषक्वश्य ज्ञापकः सत्त्ववानपि सर्व औषधक्षमे देहे यूनः पुंसोजितात्मनः अमर्मगो अल्पहेत्वग्र रूपो रूपो अनुपद्रवः अतुल्य दुष्यदेशर्तु प्रकृति पादसंपदि ग्रहेषु अनुगुणेषु एकदोषमार्गो नवः सुखा शस्त्रादि साधनं कृच्छ्र संकरे च ततो गदः शेषद्वाद आयुषो याप्यः पथ्याभ्यासादि विपर्यये अनुपक्रम एव स्यात्थि तो अंत्य विपर्ययः तो अत्यंत विपर्ययः औत्सुक्य मोहारतिकृद दृष्ट अरिष्टो अक्षनाशनः त्यजेत् आर्तं भिषग् भूपै
द्विष्टं तेषाद्विषं द्विषम् हीनोपकरणम् अव्यग्रम् हीनोपकरणं व्यग्रम् अविधेयं गतायुषम् चण्डं शोकातुरं भीरुं कृतघ्नं वैद्यमानिनं तन्त्रस्यास्य परं चातो वक्ष्यते अध्याय संग्रहम्